प्रथमधिरतसिंहासनाय नमः। ॐ सर्वानन्दकन्दाय नमः। संविधानाय नमः। प्रकृतिवेदत्रेभ्यो नमः। विकारवेदसनेभ्यो नमः। पञ्चसन्नवर्णविद्याढ्यकर्णिकाय नमः। सूर्यमण्डलाय नमः। सममण्डलाय नमः। ब्रह्मनिमण्डलाय नमः। ॐ सत्वाय नमः। ब्रह्मदशे नमः। ॐ कमति नमः। ॐ गङ्गातराय नमः। ॐ गङ्गान्तरात्त नमः। ॐ ब्रह्मात्त नमः। ॐ लिङ्गरात्त नमः। ॐ देवमायातत्वाय नमः। कपिलं परातत्वाय नमः। लक्ष्मीं विद्यातत्वाय नमः। ॐ ब्रह्मतत्वाय नमः। पूर्वीं दीप्ताय नमः। अग्निमय सुखनाय नमः। दक्षिणे जय्याय नमः। चौथे भद्राय नमः। पश्चिमे विमुक्त्यै नमः। वायव्ये विमलाय नमः। उदये मुगाय नमः। विदुषाय नमः। मध्ये रंग सर्वदौखे श्री ब्रह्मा विष्णु शिवात्मकाय गौराय संयोग विधात्मनमः नमः। ह्रीं ह्रीं दिव्याय दिव्याय मनोज्योतिसदाराजस्य बृहस्पतिर्यज्ञविमत्सरोर्वरिसंयुज्ञसविमन्धातु विश्वदेवासयोमादिवन्तमप्रतिष्ठो योगावेदानप्रतिष्ठो दिवाकराय विद्महे प्रभाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। यदि अक्षरादत्तमेव।